वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्रयम्। सर्वेभ्यः नमः। मित्राणि, शुद्धिकौमुदी वर्गे अस्मिन् द्वितीये सत्रे भवतां सर्वेषां हार्दं स्वागतम्। प्रथमसत्रे अस्माभिः केषाञ्चित् शब्दानां विषये चिन्तनम् आसीत्। के शब्दाः शुद्धाः, के च अशुद्धाः, कानि रूपाणि शुद्धानि, कानि अशुद्धानि इति चिन्तयन्तः आस्म। शुद्धिकौमुदी ग्रन्थस्य द्वितीयस्य अध्यायस्य पृष्ठानि परिशीलयन्तः आस्म। तत्र 25 शब्दाः चिन्तिताः, तथापि 11 शब्दात् अनन्तरं केनापि तान्त्रिकदोषेण सर्वैः अग्रे यदुक्तम् इति न श्रुतम् इति अस्माभिः गतम् अभवत्। अतः इदानीं ततः आरभ्य, तन्नाम 12 शब्दात् आरभ्य चिन्तनं पुनः प्रवर्तयामहे। 12 शब्दः अस्ति लक्ष्मी शब्दः। तत्र प्रथमस्तम्भे लक्ष्मी इति विसर्गरहितं रूपं दर्शितमस्ति। द्वितीयस्तम्भे च लक्ष्मीः इति विसर्गसहितं रूपं दर्शितमस्ति। किमर्थम् एषः शब्दः अत्र विशेषतया दत्तः इति चेत्, इकारान्तशब्दाः बहवः भवन्ति, यथा नदी, गौरी इत्यादयः। सम्भाषणशिबिरादिषु तादृशनामसहिताः बह्व्यः आगच्छन्ति, यथा पार्वती, कुमुदिनी, नन्दिनी। एवं प्रकारेण कदाचित् लक्ष्मी शब्दोऽपि तथैव स्यात् इति मत्वा लक्ष्मी इति विसर्गरहितम् उच्चार्यते। प्रथमाविभक्तौ स च दोषाय इति ज्ञापयितुं लक्ष्मीः इति विसर्गसहितं रूपमेव उच्चारणीयं प्रथमाविभक्तौ। तस्य विषये ग्रन्थकारः लिखति, लक्ष्मीः इति प्रथमैकवचनान्तः शब्दः। लक्ष्मी शब्दः न ण्यन्तः, नीप्, नीश्, नीन् इति त्रयः स्त्रीप्रत्ययाः सन्ति। ते प्रत्ययाः भवन्ति चेत् सः ण्यन्तः इति कथ्यते। ण्यन्तशब्दः अस्ति चेत् तस्य सुप्रत्ययस्य लोपः भवति, किन्तु एषः ण्यन्तः शब्दः नास्ति। अत्र तु उणादिः ई इति प्रत्ययः लक्ष्मी इत्यत्र। अतः सुप्रत्ययः यः आगच्छति तस्य सुपः लोपः नास्ति। अतः पुनः विसर्गः भवति, रेफः भवति, विसर्गः भवति, लक्ष्मीः इति तिष्ठति। अतः विसर्गः तु तत्र श्रूयते एव प्रथमाविभक्तौ। अतः लक्ष्मीः श्रीमन्नारायणस्य पत्नी इति वाक्यप्रयोगः करणीयः। यतः लक्ष्मीः इति व्याख्यातमस्ति, अतः एव विजयलक्ष्मीः, भाग्यलक्ष्मीः, श्रीलक्ष्मीः इत्यादयः ये शब्दाः सन्ति, तेषु सर्वेषु अपि शब्देषु विसर्गः उच्चारणीयः एव प्रथमाविभक्तौ। अग्रे अस्ति श्री शब्दः।
श्री श्रीः तथैव दर्शितमस्ति अत्रापि। श्री शब्दोपि न ण्यन्तः अपितु क्विप् प्रत्ययान्तः। अतः तस्यापि प्रथमा विभक्ति एकवचने न सुलोपः। अतः शीः इति विसर्गसहितं रूपमेव शुद्धम्। भ्रान्त्या लक्ष्मी इति वा श्री इति वा विसर्गरहितं रूपं प्रथमा विभक्तौ न उच्चारणीयम्। परिचयकारणादि संदर्भे एषा अस्ति प्रसन्नलक्ष्मी न वक्तव्यम्, एषा अस्ति प्रसन्नलक्ष्मीः। एवमेव इयमस्ति विजयश्रीः, विसर्गसहितं रूपमेव उच्चारणीयम्। चतुर्दशः शब्दः अस्ति चञ्चू। शुद्धं रूपमस्ति चञ्चूः। ऊकारान्तः चञ्चू शब्दः। पक्षी आहारादिकं वस्तु येन गृह्णाति अथवा यया गृह्णाति सा उच्यते चञ्चूः। केषुचित् कोशेषु चञ्चुः इत्यपि रूपं दृश्यते। अस्तु नाम तमपि अङ्गीकुर्मः, किन्तु उभयत्रापि चञ्चुः अथवा चञ्चूः उभयत्रापि विसर्गः श्रूयते एव। ग्रन्थकारः वाक्यं लिखति अत्रापि सुपः लोपस्य न प्रसक्तिः, सकारः विसर्गः भवति। अतः चञ्चूः अथवा चञ्चुः विसर्गसहित रूपमेव उच्चारणीयम्। पंचदशः शब्दः अस्ति ऋग्वेदः, ऋग्वेदः, ऋग्वेदः। उच्चारणस्य विषये अस्माभिः बहु चर्चा करणीया नास्ति। देशस्य विविधेषु स्थानेषु भिन्न भिन्न प्रकारेण उच्चारणं प्रचलति। अधिकं न कथयामः, तथापि ऋग्वेदः उकारसहिततया उच्चारणं, रेफस्य उकारसहिततया उच्चारणं ऋग्वेदः इति वा, ऋग्वेदः रेफस्य इकारसहिततया उच्चारणं वा दोषाय। शुद्धं रूपमस्ति ऋग्वेदः, ऋग्वेदः। ग्रन्थकारः लिखति ऋच्यन्ते स्तूयन्ते देवाः अनया इति ऋक्। ऋचस्तुतौ धातुः क्विप् प्रत्ययः ऋक् इति शब्दः निष्पन्नः भवति। ऋक् वेदः, ऋग्वेदः। ऋक् शब्दः स्वरादिः अ आ इ ई उ ऊ ऋ ऋ यद्वदामः, स्वरादिः न तु रेफादिः य व र ल इति यद्वदामः तत्र विद्यमानः रेफः न, रेफादिः न, अपि तु स्वरादिः अस्ति। तस्मात् कारणात् ऋग्वेदः इति उच्चारणं साधु। समानम् अग्रे ऋषिः, ऋषिः, ऋषिः। अस्य शब्दस्यापि सा एव गतिः। ऋषि शब्दः गत्यर्थकात् ऋषि गतौ इति धातुतः उत्पन्नः अस्ति। ऋषि शब्दः ऋषति ज्ञानेन संसारपारम् इति ऋषिः। शब्दोऽयमपि स्वरादिः। प्रादेशिकभाषासु रेफादिः क्वचित् लिख्येत भ्रान्त्या। अतः वयं भ्रान्ताः न भवेम। ऋग्वेदः इति ऋषिः इत्येव प्रयोगं कुर्मः। अग्रे अस्ति वधू शब्दः। वधू अस्ति, वधूः विसर्गसहितं रूपमस्ति। अनयोर्मध्येपि विसर्गसहितं रूपमेव शुद्धम्।
वधूः इति शब्दः एव शुद्धः। ऊकारन्तत्वात् न सुपः लोपः। सकारस्य विसर्गः भवति, अतः वधूः इत्येव शब्दः तिष्ठति। एषा मम पुत्रवधूः इति परिचयं कारयितुं शक्नोमि। वधू इति न वधूः, वधूः इव पुत्रवधूः शब्दः भवति। अनन्तरमस्ति दधिः दधि शब्दद्वयं दर्शितमस्ति। दधिः दधि प्रथमं विसर्गसहितं रूपं दर्शितमस्ति दधिः इति। किमर्थम् इति चेत् प्राथमिकं संस्कृताभ्यासं ये कुर्वन्ति, सम्भाषणशिबिरादिषु तु इकारान्त उकारान्त शब्दानां प्रयोगः एव नास्ति। तदनन्तरस्तरे रविः, कविः, ऋषिः इत्यादीनां शब्दानां प्रयोगं कुर्वन्ति। तदनुसृत्य तथैव दधिः इति केचन वदन्ति, किन्तु दधि इति रूपं प्रयोक्तव्यम्। एषः इकारान्त नपुंसकलिंग शब्दः अस्ति। नपुंसके सुप्रत्ययस्य लोपः विहितः अस्ति। स्वमोर्नपुंसकात् इति सूत्रमस्ति। तस्मात् कारणात् तत्र विसर्गः न श्रूयते, दधिः इति न दधि इति। समानावस्था द्वितीया विभक्तौ अपि यदि दधिः इति स्यात् तद्वदेव दधिम् इति वदेम, किन्तु तथा न वक्तव्यं, दधि इत्येव वक्तव्यं द्वितीया विभक्तौ अपि। काचित् सुप्रसिद्धा कथा अस्ति, प्रसंगवशात् केवलं कथयामि। चंपू भारतं लिखितवान् अस्ति अनन्तभट्टः। तस्य जीवनसम्बन्धे एषा कथा कदाचित् श्राव्यते। यदा अहं छात्रः आसं तदा अस्माकं पाठ्यपुस्तके एषा कथा आसीत्। तस्य पितापि विद्वान्, भ्रातरः अपि विद्वांसः, किन्तु अनन्तभट्टः किञ्चिदिव मन्दमतिः आसीत्। तथापि कयाचित् विदुष्या सह तस्य परिणयः जातः। कस्मिंश्चित् दिने सर्वेपि गृहे भोजनार्थम् उपविष्टाः आसन्। महिलाः परिवेशयन्त्यः आसन्। भोजनमध्ये अनन्तभट्टः इतः एव पत्नीमुद्दिश्य दधिमानय इति उच्चैः वाक्यम् उक्तवान्। दधिमानय, प्रायशः सः दधि इष्टवान्। द्वितीया विभक्तौ दधिम् इति चिन्तयित्वा दधिमानय इति उक्तवान् अपि स्यात् सः, किन्तु सः तथा उक्तवान् इति मत्वा सर्वे उच्चैः हसितवन्तः। तदा तस्य लज्जा जाता इति। झटिति तस्य पत्नी पाकशालातः तक्रपात्रं स्वीकृत्य आगतवती। तस्मै तक्रं परिवेशयन्ती अन्यान् उद्दिश्य उक्तवती। किमर्थं हसन्ति? तेन शुद्धमेव रूपं प्रयुक्तमस्ति। दधि मा आनय, दधिमानय इति तेन उक्तमस्ति इति उक्त्वा पत्युः मानसंरक्षणं कृतवती इति। किमर्थम् एषः प्रसङ्गः स्मृतः इति चेत्, वयमपि कदाचित् अहं दधिं खादामि, आपणं गत्वा दधिम् आनयामि इत्यादिकं वदेम। तत् न भवेत् इति कारणतः स्मारितमस्ति दधि आनयामि, दधि खादामि इत्यादीनि वाक्यानि वक्तव्यानि। तथैव अग्रिमः शब्दः अस्ति श्मश्रुः, श्मश्रु। अत्रापि श्मश्रु इत्यत्रापि सुपः लोपः एव। अतः
श्मश्रु इति विसर्गरहितं रूपमेव साधु। श्मश्रु इति विसर्गरहितं रूपमेव साधु। प्रथमा विभक्तौ द्वितीया विभक्तौ च एतत् मम श्मश्रु अस्ति। एतादृश वाक्यानि वक्तुं शक्नुमः। श्मश्रु कर्तयामि द्वितीया विभक्तौ। एतादृश वाक्यानि वयं वक्तुं शक्नुमः। अनन्तरमस्ति जानु शब्दः। जानुः जानु रूपद्वयं दर्शितमस्ति। अत्र जानु इति विसर्गरहितं रूपं यदस्ति तदेव शुद्धम्। नपुंसकत्वात् अत्रापि विसर्गस्य अश्रवणम्। स्वमोर्नपुंसकात् इति पूर्वमेव सूत्रम् उक्तमस्ति। तस्मात् कारणात् विसर्गः न श्रूयते। अतः जानु इति विसर्गरहितं रूपं शुद्धमस्ति। अतः जानु स्मृशामि इत्यादि वाक्यानि अस्माभिः वक्तव्यानि सन्ति। अनन्तरमस्ति स्यालः श्यालः। स्यालः श्यालः प्रथमशब्दे दन्त्यः सकारः उच्चारितः अस्ति। द्वितीयशब्दे श्यालः तालव्यः षकारः उच्चारितः अस्ति। अनयोर्मध्ये श्यालः इति रूपं साधु अस्ति। श्याल शब्दः शादेः शैङ् धातोः उत्पन्नः। अतः श्यालः इति षकारादिरूपमेव युक्तम्। भगवद्गीतायां प्रयोगो यथा ग्रन्थकारः मध्ये मध्ये प्रामाणिकान् कांश्चित् प्रयोगान् अपि दर्शयति। तथैव अत्र भगवद्गीतायाः प्रयोगं दर्शितवान् अस्ति। मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा। तत्र श्यालाः इत्येव स्पष्टतया उक्तमस्ति, न तु स्यालाः। कदाचित् प्रदेशभेदकारणतः वयं स्याला इति वदेम, किन्तु परिष्कारः आनेतव्यः। शुद्धं रूपं तु श्यालः इत्येव। अनन्तरमस्ति श्वशुरः श्वशुरः। समानम् अत्रापि तथैव। स्वसुरः न श्वशुरशब्दोऽपि षकारादिः। श्वशुरः इत्येव वक्तव्यं, न तु सकारादिः। अतः श्वशुरः इत्येव शुद्धं, न तु स्वशुरः इति। तो स्वसुरः इति तु अशुद्धमेव पुनः। स्वशुरः अपि न स्वसुरः अपि न श्वशुरः इत्येव शुद्धं रूपम्। श्वशुरः आगतः अस्ति, अतः अनन्तरं श्वश्रूः अपि आगच्छति। अग्रिमः शब्दः अस्ति श्वश्रूः। स्वश्रू श्वश्रू श्वश्रूः त्रीणि रूपाणि दर्शितानि सन्ति। अत्र अन्तिमं रूपं यदस्ति श्वश्रूः विसर्गसहितं तदेव शुद्धम्। प्रथमं रूपं तु अस्ति स्वश्रू। अत्र सकारः अपि उक्तः अस्ति, विसर्गः उक्तः नास्ति। द्वितीये तु श्वश्रू इति, यद्यपि प्रथमं षकारः उच्चारितः अस्ति तथापि विसर्गः उक्तः नास्ति। शुद्धं रूपं तु श्वश्रूः इत्येव। अतः एषा महोदया मम श्वश्रूः इत्येवं वाक्यप्रयोगः करणीयः। अग्रिमः शब्दः अस्ति श्मशानं श्मशानम्। एतानि उदाहरणानि किमर्थं स्वीकृतानि इति चेत् अहं पूर्वमपि उक्तवान्। प्रायः अस्माकं मातृभाषासु एवम् उच्चारणं क्रियते। अस्माकं ग्रामात् बहिः श्मशानम् अस्ति,
श्मशाने भूतप्रेतादयः सञ्चरन्ति एतादृशप्रयोगान् वयं कुर्मः किन्तु इदं श्मशानं न अपि तु श्मशानम् आरम्भे षकारस्य उच्चारणं करणीयम् किमर्थम् इति चेत् श्मशान शब्दस्य अर्थः कः इति चेत् शवाः यत्र शेरते तद्भवति श्मशानम् तच्च षकारादिः सकारादिः कुत्रापि न दृष्टचरः अतः श्मशानम् इत्येव लेखनीयम् उच्चारणमपि तथैव करणीयम् अग्रिमः शब्दः अस्ति ह्रस्वः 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 सम्भाषणशिबिरेषु वयं पश्यामः शिक्षकाः एकं दीर्घं दण्डं दर्शयन्ति दण्डः दीर्घः अस्ति अन्यं लघुदण्डं दर्शयन्ति दण्डः ह्रस्वः अस्ति बहवः तथा वदन्ति न वक्तव्यं दण्डः ह्रस्वः अस्ति ह्रस्वः किमर्थम् इति चेत् ह्रस्वः इत्यत्र ह्रसधातुः सः रेफयुक्तः न तु ऋकारयुक्तः स्वराणां मध्ये यः ऋकारः अस्ति तद्युक्तः नास्ति अपि तु रेफयुक्तः अस्ति अतः ह्रस्वः इति ह्रस्वः इति ऋकारयुक्तस्य रूपस्य प्रयोगः तु भ्रान्त्या रेफः एव प्रयोक्तव्यः स्मर्तव्यं शिबिरशिक्षकैः एकः दीर्घः दण्डः अन्यः दण्डः ह्रस्वः दण्डः तथा प्रयोगः करणीयः अनन्तरमस्ति बहुर्वीहिः बहुव्रीहिः शब्दद्वयमस्ति बहुर्वीहिः बहुव्रीहिः अनयोः शब्दयोः मध्ये बहुव्रीहिः इत्येव शुद्धम् शेषो बहुव्रीहिः इति पाणिनिसूत्रे प्रयोगः पाणिनिः स्वयं स्वकीये सूत्रे बहुव्रीहिः इत्येव प्रयोगं कृतवान् अस्ति अतः बहुव्रीहिः इत्येव वक्तव्यं बहुर्वीहिः इति तु अज्ञानमूलः एव प्रयोगः मध्ये अहं सूचनाद्वयं वदामि वर्गसम्बन्धे सूचनाद्वयं स्मरणीयमस्ति एषः वर्गः इतः परं यदा यदा भवति प्रतिसत्रं 45 निमेषात्मकं भवति सत्रम् एकघण्टाना 45 निमेषाः एव 11 वादनतः पादोन 12 वादनपर्यन्तम् एका सूचना द्वितीया सूचना अस्ति केचन पाठसम्बन्धे कानश्चित् प्रश्नान् प्रष्टुमिच्छन्ति संशयान् प्रष्टुमिच्छन्ति तेषां साक्षात् इंटराक्शन अत्र किंचित् क्लेशाय अस्ति अतः एकेपि तथा प्रश्नान् प्रष्टुम् इच्छन्ति चेत् काचित् संख्या सूच्यते अस्माकं राजस्थानस्य प्रमुखः कार्यकर्ता अस्ति तगसिंहराजपुरोहितः तस्य दूरभाषा संख्या मया उच्यते 9440052589 आङ्ग्लसङ्ख्याः वदामि 9460052589 एतस्यै संख्यायै वाट्सएप रूपेण भवतः संशयान् प्रेषयन्ति चेत् सः अनन्तरं मह्यं प्रेषयति अग्रिमे सत्रे तद्विषये यदहं वक्तुं शक्नोमि तद् यथामति वदिष्यामि एषा सूचना प्रकृतमनुसरामः
बहुव्रीहि शब्दः समाप्तः अस्ति। अनन्तरम् अस्ति प्रबोधनं प्रबोधनम्। अत्र प्रथमं रूपं यदस्ति प्रबोधनं, बकारस्य महाप्राणप्रयोगः कृतः अस्ति। अत्र दोषः प्रबोधनम् इति रूपं शुद्धम्। प्रबोधनम् इत्यत्र धातुः अस्ति बुध धातुः। तत्र बकारः अल्पप्राणः न तु महाप्राणः, अतः बोधनं प्रबोधनम् इति रूपं शुद्धम्। अग्रिमः शब्दः अस्ति अगाधः अगाधः अगाधः। प्रथमं दर्शितमस्ति अगाधः, अनन्तरमस्ति अगाधः। अतिगभीरम् इत्यर्थे एतस्य शब्दस्य प्रयोगः क्रियते। कश्चन महानुभावः अस्ति, तस्य न्यायशास्त्रे अगाधं पाण्डित्यमस्ति इति वयं वदामः कदाचित्। अगाधं पाण्डित्यं न, तथा न वक्तव्यम्। अगाधं पाण्डित्यमस्ति। अगाधः इत्यत्र गाधृ धातुः। तत्र गकारः कवर्ग तृतीयः ग। गकारस्य महाप्राणधातु भ्रान्त्या। वयं भ्रान्त्या एव तथा उच्चारणं कुर्मः। अग्रिमम् उदाहरणम् इतोपि आकर्षकमस्ति। गर्जनं गर्जनं। प्रथमं रूपं दर्शितमस्ति गर्जनं, द्वितीयं रूपं दर्शितमस्ति गर्जनं। प्रायः सर्वासु मातृभाषासु अपि बहवः गर्जनम् इति प्रयोगं कुर्वन्ति। कन्नड भाषायां कदाचित् चलच्चित्रस्य नामापि कुत्रचित् गर्जनम् इति दत्तमस्ति। एतदपि भ्रान्तिमूलमेव। गर्जनम् इत्यत्र गर्ज धातुः। तत्र गकारः अल्पप्राणः। केचन अत्र समर्थनमपि कुर्वन्ति। व्याघ्र सिंहादयः क्रूराः प्राणिनः, ते भयंकरं गर्जनं कुर्वन्ति। अतः तत्र क्रूरत्वं ख्यापयितुं गर्जनम् इति प्रयोगः क्रियते। व्याघ्रादीनां स्वभावः कठोरः भवति इति गर्जनशब्दे महाप्राणप्रयोगः एव वरम् इति केचन वदन्ति, किन्तु एषः वादः बालिशः वादः। अतः अस्माभिस्तु गर्जनम् इत्येव वक्तव्यम् इति ग्रन्थकारः लिखति। गर्जनम्। अनन्तरमस्ति निश्वस्य निश्वस्य। प्रथमवारं यद् उच्चारणं कृतमस्ति निश्वस्य, नि अनन्तरम् एकः शकारः अनन्तरं वकारः, निश्वस्य। किन्तु तथा न, निश्वस्य। अत्र पुनः द्विधा अस्ति। निश्वस्य इत्यत्र श्वस धातुः, निस्सिति उपसर्गः च। श्वस धातोः आदौ शकारः अस्ति एव। निस्सित्यत्र उपसर्गे यः सकारः अस्ति तस्य लोपः तु नास्ति कथमपि। अतः सः सकारः विसर्गरूपेण उच्चारणीयः अथवा शकाररूपेण वा दृश्यते एव। तस्मात् कारणात् निश्वस्य अथवा निश्वस्य प्रायशः उच्चारणद्वयमपि समानमेव श्रूयते, किन्तु एकत्र विसर्गः एकत्र शकारः, तत्सहिततया एव उच्चारः करणीयः, न तु निश्वस्य इति अशुद्धं रूपं न प्रयोक्तव्यम्। अग्रे अस्ति शत्रुप्रत्ययः
शत्रुप्रत्ययः। बहवः प्रत्ययाः सन्ति, तत्र एषः कश्चन प्रत्ययः अस्ति, सः शत्रुप्रत्ययः नास्ति, अपि तु शत्रुप्रत्ययः अस्ति। शत्रुप्रत्ययः इत्यत्र प्रत्ययस्य नाम शत्रु इति, न तु शत्रु इति। वैरी इत्यस्य अर्थस्य बोधकं पदं तु शत्रुः इत्यस्ति। भ्रान्तैः कदाचित् त्वयोः व्यामिश्रणं क्रियते। व्याकरणपाठनसमये कदाचित् शत्रुप्रत्ययः आयाति अथवा आगच्छति इति वाक्यप्रयोगसमये अत्र शत्रु आयाति इति कथनमस्ति। तस्मिन् अर्थे अत्र शत्रु आयाति इति वदामश्चेत् अन्यः एव अर्थः भविष्यति, किन्तु एषः शत्रुप्रत्ययः। अनन्तरमस्ति नाण्यकम् इति एकः शब्दः, नाणकम् इति अपरः शब्दः। तत्र नाणकम् इत्येव शुद्धं रूपम् अस्ति। वयं वदामः धनपत्रम् अस्ति, पुनः किञ्चित् नाणकम् अस्ति इति वदामः। तस्मिन् अर्थे नाण्यकम् इति वदन्ति। किमर्थं नाण्यकम् इति वदन्ति इति चेत् प्रायः मातृभाषासु नाण्यशब्दस्य प्रयोगः अस्ति। नाणकं नाम मुद्राङ्कितं वस्तु, काइन् इत्यर्थः। प्रयोगः यथा एषा नाणकमोषिका इति मृच्छकटिकनाटके शकारस्य वचनमस्ति, तत्र नाणकशब्दस्य प्रयोगः कृतः अस्ति। नाण्यकशब्दस्तु कुत्रापि न प्रयुक्तपूर्वः संस्कृते। इतरभाषासु स्यात् नाम, संस्कृते तु नाणकशब्दः शुद्धः। अतः अस्माभिः नाणकानि सन्ति, अहं नाणकं ददामि, तादृशवाक्यानामेव प्रयोगः करणीयः। अनन्तरमस्ति कोट्याधिपतिः, कोट्यधिपतिः। को भविष्यति कोट्याधिपतिः इति केचन वदन्ति। वयं वदामः संस्कृते तु कोऽपि कोट्याधिपतिः न भविष्यति। यदि कश्चित् भविष्यति सः कोट्यधिपतिः भविष्यति। कोटि शब्दः अस्ति, अधिपति शब्दः अस्ति। अनयोः यदि एण् सन्धिः भवति कोट्यधिपतिः। सन्ध्यनन्तरम् आकारस्य प्रवेशस्य न कापि प्रसक्तिः। आधिपतिः इति तु पदं नास्ति, आधिपत्यम् अस्ति, किन्तु आधिपतिः इति तु पदं नास्ति। अतः कोट्यधिपतिः इत्येव साधु। अत एव मया उक्तं कोऽपि संस्कृतज्ञः कोट्याधिपतिः न भविष्यति, अपि तु कोट्यधिपतिः भविष्यति। अग्रिमः शब्दः अस्ति शृणोति, शृणोति, शृणोति। प्रथमं यद्रूपं दर्शितमस्ति अत्र शृणोति, शकारः अनन्तरं रेफः अनन्तरम् उकारः, शृणोति। अनन्तरं शृणोति, शकारः रेफः अनन्तरं ऋकारः। अन्ते तु दर्शितमस्ति शृणोति, शकारः अनन्तरं ऋकारः। एतेषां मध्ये शृणोति इत्येव साधुरूपम्। ग्रन्थकारः लिखति शृणोति इति शुद्धं रूपम्। यद्यपि धातुः शृ